अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याम् अष्टलक्ष्मी महोत्सवस्य उद्घाटनं कुर्यात्। पूर्वोत्तरक्षेत्रस्य समेषामपि अष्टराज्यानां संस्कृतिः नयनगोचरी स्यात्। महापरिनिर्वाण दिवसावसरे देशः संविधान निर्मातुः डॉक्टर भीमराव अम्बेडकर वर्यं नमति। देशे अद्य अनेके कार्यक्रमाः आयोजिताः भवेयुः। भारतीय रिजर्व बैंकेन अद्य स्वीय द्वैमासिक मौद्रिक नीति समीक्षायाः घोषणा करिष्यते। तावत् गतवर्षस्य फेब्रुवरी मासतः रेपो दर इति निक्षेपमितौ न कथमपि परिवर्तनं समङ्कितम्। विदेशवार्तायां संयुक्तराज्यामेरिकादेशस्य कैलिफोर्निया क्षेत्रे 7.0 मितायाः तीव्रतायाः भूकम्पः समनुभूतः। तावत् उद्घोषिता झञ्झावातपरा सञ्चेतना प्रत्यावर्तितं गता। अपि च क्रीडावार्तायां क्रिकेट क्रीडायां भारत ऑस्ट्रेलिया देशयोः मध्ये द्वितीया निकषस्पर्धा अद्य प्रभृति। एडिलेड क्रीडाङ्गणे खेलिष्यते पञ्चस्पर्धान्वितायाः श्रृङ्खलायाः मात्रमेकम् अहोरात्रात्मिकी क्रीडा। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां भारतमण्डपम् इत्यत्र अष्टलक्ष्मी महोत्सवस्य उद्घाटनं कुर्यात्। त्रिदिवसीयस्य अस्य सांस्कृतिकमहोत्सवस्य आयोजनं डिसेम्बर् मासस्य 8 दिनाङ्कं यावत् भविष्यति। अयं महोत्सवः पूर्वोत्तरभारतस्य विशाल सांस्कृतिकरिक्थस्य प्रदर्शनं भविष्यति, यत्र पारम्परिककलाः, शिल्प, सांस्कृतिकप्रथानां च विविधताः एकत्रिताः भविष्यन्ति। महोत्सवे अत्र शिल्पप्रदर्शिन्यः, ग्रामीणहट्ट, राज्यविशेषमण्डपानि पूर्वोत्तरक्षेत्रस्य विकासाय महत्त्वपूर्णक्षेत्रेषु प्राविधिकसत्राणि आयोजयिष्यन्ते। प्रमुखेषु कार्यक्रमेषु निवेशकसम्मेलनं, क्रेता विक्रेता समागमः च सम्मिलितः अस्ति। भारतयात्रायाम् आगतः भूटान नरेशः जिग्मे खिसर नामग्याल वांगचुक इत्येषः गतदिने नवदिल्ल्यां प्रधानमन्त्रिणं नरेन्द्र मोदिनम् अमिलत्। तावत् भूटान नरेशः जिग्मे खेसर नामग्याल वांगचुक इत्येषौ गतदिनात् आरभ्य भारतस्य दिवसद्वयं यावत् आधिकारिकयात्रायाम् अस्ति। नवदिल्लीम् आगत्य तस्य स्वागतं विदेशमन्त्रिणा डॉक्टर एस जयशंकरेण विहितम्। विदेशमन्त्री तेन सह सामाजिकान्तर्जालपटले संस्थाप्य लिखितवान् यत् तस्य यात्रया अस्माकं मित्रतायाः अद्वितीयबन्धनम् अधिकं सुदृढं भविष्यति। अस्याः यात्रायाः उद्देश्यं द्वयोः देशयोः सम्बन्धान् अधिकं दृढीकरणम् अस्ति। महाराष्ट्रे नूतनप्रशासनस्य शपथग्रहणसमारोहः ह्यः सम्पन्नताङ्गतः। नूतनमुख्यमन्त्रित्वेन देवेन्द्र फडणवीसः शपथं स्वीकृतवान्। सहैव उपमुख्यमन्त्रित्वेन एकनाथ शिन्दे इत्यसौ अथ अजित पवारः शपथवचनं स्वीकृतवन्तौ। प्रधानमन्त्रिणं नरेन्द्र मोदिनं समेत्य एनडीए संयुत्याः दिग्गजनेतारः एतस्मिन् अवसरे उपस्थिताः आसन्। तावत् देवेन्द्र फडणवीस इत्यसौ तृतीयवारं महाराष्ट्रस्य मुख्यमन्त्रिपदस्य शपथं स्वीकृतवान्। एतस्मिन् शपथग्रहणसमारोहे सहस्रशः जनाः सम्मिलिताः जाताः। तत्रैव महाराष्ट्रे विधानसभायाः त्रिदिनात्मकं विशेषसत्रं प्रवर्तमानस्य 7 दिनाङ्कतः 9 दिनाङ्कं यावत् मुम्बईनगरे आयोजयिष्यते। अत्रान्तरे नवनिर्वाचिताः विधायकाः शपथं ग्रहीष्यन्ति। विधानसभायाः अध्यक्षस्य चयनमपि अत्रान्तरे एव भविष्यति। विधानसभायाः सूत्रानुसारं राज्ये विधानमण्डलस्य शीतकालीनं सत्रं प्रवर्तमानस्य 16 दिनाङ्कतः 21 दिनाङ्कं यावत् नागपुरे आयोजयिष्यते। संविधान निर्मातुः बाबा साहेब डॉक्टर भीमराव अम्बेडकर वर्यस्य अद्य 69तम पुण्यतिथिः अस्ति। बाबा साहेब वर्यस्य पुण्यतिथिः महापरिनिर्वाण दिवसत्वेन आचर्यते।
गतशताब्दस्य 91तमे वर्षे एप्रिल मासस्य 14 दिनाङ्के जन्मलब्धः बाबासाहेब वर्यः एकः न्यायविद्, विचारकः, अर्थशास्त्री अथ सामाजिकपरिवर्तकत्वेन स्मर्यते, यो हि खलु निजजीवनं समानतायाः अथ जात्याधारितभेदभावस्य निराकरणाय समर्पितवान् आसीत्। अवधेयं यत् डॉक्टर भीमराव अम्बेडकर वर्यः स्वतन्त्रतायाः पश्चात् नेहरू मन्त्रिमण्डले विधि न्यायमन्त्रित्वेन पदभारं सम्भालितवान्। परं नेहरू नीतिम् अवलम्ब्य असहमतः सन् असौ 4 वर्षानन्तरं स्वपदात् त्यागपत्रं प्रदत्तवान्। आजीवनं शोषितानां, दलितानां, वञ्चितानां च अधिकारार्थं सङ्घर्षरतस्य डॉक्टर भीमराव अम्बेडकर वर्यस्य गतशताब्दस्य 56तमे वर्षे डिसेम्बर् मासस्य 6 दिनाङ्के दिल्ल्यां निधनं सञ्जातम्। यद्धि महापरिनिर्वाणत्वेन परिपाल्यते, तावत् बाबासाहेब वर्यः गतशताब्दस्य 90तमे वर्षे भारतरत्नसम्मानेन अपि सम्मानितं गतः आसीत्। भारतीय रिजर्व बैंकेन अद्य स्वीय द्वैमासिक मौद्रिकनीतिपरायाः समीक्षायाः घोषणा करिष्यते। भारतीय रिजर्व बैंकस्य अध्यक्षस्य शक्तिकान्तदासस्य अध्यक्षतायां मौद्रिकनीतिसमित्या उपभोक्तृमूल्यसूचकाङ्के वृद्धिमालक्ष्य बुधवासरे विचारविमर्शः समारब्धः आसीत्। ध्येयं यत् गतवर्षस्य फेब्रुवरी मासतः रेपो दर इति निक्षेपमितौ न कथमपि परिवर्तनं सञ्जातमस्ति। PSLV C-59 इत्यस्मिन् याने यूरोपीयान्तरिक्षसङ्घटनस्य प्रोबा-3 सौराभियानस्य प्रक्षेपणं जातम्। एतत् प्रक्षेपणम् आन्ध्रप्रदेशस्य श्रीहरिकोटाक्षेत्रे सतीशधवनान्तरिक्षकेन्द्रात् कृतम्। अस्य अभियानस्य प्रक्षेपणस्य कार्यं भारतीयान्तरिक्षानुसन्धानस्य अस्ति। उत्तरप्रदेशस्य सम्भलक्षेत्रे सञ्जातहिंसायाः अनन्तरम् आरक्ष्यन्वेषणाभियानं तृतीये अर्थात् गतदिने अपि प्रवर्तितम्। अन्वीक्षणावधौ आरक्षिभिः महती सफलता प्राप्ता। एतदनु अनेकानि शस्त्रास्त्राणि, सन्दिग्धवस्तूनि च आरक्षिभिः प्राप्तानि। ध्येयं यत् एतस्मिन् हिंसाप्रकरणे साम्प्रतं यावत् 34 जनाः निगडिताः जाताः। तावत् सम्भलहिंसाप्रकरणे आरक्ष्यधीक्षकः कृष्णकुमारः बिश्नोई उक्तवान् यत् जनपदे प्राक्तनशान्तिसमितिः भग्ना कृतं गता, अथ नवा एका समितिः निर्मितं गता अस्ति। को जो इंसिडेंट हुआ था, बड़ा ही अनफॉर्चुनेट इंसिडेंट था, जिसमें 29 पुलिसकर्मी चोटिल हुए और 4 लोगों की अनफॉर्चुनेट डेथ हुई। उसके अनुक्रम में अभी तक 34 लोगों को गिरफ्तार किया जा चुका है। जितने भी लोगों द्वारा पब्लिक प्रॉपर्टी को डिस्ट्रॉय किया गया है या किसी की प्राइवेट प्रॉपर्टी को डिस्ट्रॉय किया गया है, उन लोगों के द्वारा जो भी क्लेम है उसका आकलन करवाया जा रहा है। उसका आकलन हो चुका है और उस आकलन को भीड़ में जिन उपद्रवियों द्वारा इस प्रॉपर्टी को डिस्ट्रॉय किया गया था, उन्हीं लोगों से वसूलने की जो तैयारी है। संयुक्त राज्य अमेरिका देशस्य कैलिफोर्निया क्षेत्रे प्रचंड भूकंपः समनुभूतं गतः। तावत् भूकंप परीक्षणयन्त्रे भूकंपस्य तीव्रता 7.0 मिता समङ्कितं गता। सूचनानुसारं भूकंपकेन्द्रं 10 किलोमीटर मितम् अधः आसीत्। तावत् भूकंपस्य तीव्रतामालक्ष्य संयुक्त राज्य अमेरिका देशस्य झञ्झावातकेन्द्रेण झञ्झावातपरा सञ्चेतना प्रकाशिता आसीत्, या हि खलु साम्प्रतं प्रत्यावर्तितं गता। क्रीडावार्तायां भारत ऑस्ट्रेलिया देशयोः मध्ये गावस्कर ट्रॉफी इत्यस्य द्वितीया निकषस्पर्धा अद्य प्रभृति खेलिष्यते। एडिलेड क्रीडाङ्गणे खेलिष्यते। एषा स्पर्धा भारतीय समयानुसारं प्रातः 9:30 आरप्स्यते। अवधेयं यत् 5 स्पर्धान्वितायाः श्रृङ्खलायाः मात्रमेकम् अहोरात्रात्मिकी क्रीडा एषा भविष्यति। एतद्वार्ता संस्करणं सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।